Namaskaram to all. This is record of today's class. Om Punatite parisrutam somam suryasya duhita Varena shashvatatana Tami manvi samarya gribhnanti yoshano dasha स्वसारः पार्ये दिवि तमीं हिन्वन्त्यग्रुवो धमन्ति बाकुरन्दृतिम् त्रिधातु वारणं मधु अभी इममज्ञा उत श्रीणन्ति धेनवशिषुम् सोममिन्द्राय पातवे अस्येदिन्द्रो मदेष्वा विश्वा वृत्राणि जिघ्नते शूरो मघा च मंहते। ओम